మనసులో వారి సంకల్పం ఉంది కాబట్టి మనం ఈ ప్రయత్నం దాకా ఇక్కడ దాకా వచ్చాం. ఆయన వేసిన పారు అంత పైకి రావాలి. అస్తు వయం ప్రార్థన ఆరంభమని వ్యవహారాలు అందరూ వచ్చారా? పూర్ణమః పాణిపాత్యాయ సందీర్ఘ శబ్దేభ్య సంప్రదాయేభ్య गतकक्षायां वयम् अत्र पूर्वसूत्रप्रकरणे कच्चन सूत्राणि दृष्टवन्तः. तत्र वहाभ्रेलिहः इति सूत्रं दृष्टं. तदनन्तरं परिमाणे पचः इत्यारभ्य द्रष्टव्यम्. एकं क्षणं पचानि धातुवेना परिमाणे पचः परिमाणे कर्मणि पचि विस्तारेण पचि विस्तारेण उपचिष्पाके तल्ली పచ్చి విస్తారు ధాతు ఉంది కదా ఉంటుంది. దాని అర్థం వేరు. పంచ ప్రపంచ పంచ పంచ వస్తుంది ప్రపంచం పంచ వచ్చి పరిమాణవాచి ఉపపదత్వం అనేది సంభవించాలి. దుపుష్పాకే ఉందిలే దుపుష్పా ధాతు అదే దుపుష్పాకే పరిమాణే దుపచష్పాకే అనేది ఇక్కడ దుపచష్ అనేది అదే గ్రహించాలని నియమం లేదు. ఇంకా చాలా ధాతువులు ఉన్నాయి. అప్పుడు ఏదైనా గ్రహించవచ్చు. కానీ దానికి తగ్గట్టుగా వేదాంతరంలోనో శాఖాంతరంలో పరం శిష్టప్రయోగం ఉండాలి. అంటే పచివిస్తాయ ధాతు ఉంది. పచతి పపాచానా అవును తల్లి. ఎప్పుడో చిన్నప్పుడు చదువుకున్నప్పుడు గుర్తొస్తాయి వాళ్ళ. ఎప్పుడు 4 ఏళ్ళు 5 ఏళ్ళు చదువుకున్నాను. నాకు 65 ఏళ్ళు పచివిస్తారు. परिमाणे पचः अत्र कर्मण्यस्मात् कर्मणि वर्तते. परिमाणे कर्मणि परिमाणे कर्मणि पचु धातोः खश् प्रत्ययः भवति. यदि खश् इत्यस्मात् खश् इत्यं वर्तते तर्हि परिमाणे कर्मणि पचु धातोः खश् प्रत्ययः भवति. అది కూడా పరిణామాధ్యాయ ప్రపంచం అన్నప్పుడు प्रश्नः इत्युक्ते परिमाणं नाम गुणः तस्य कर्मत्वं न सम्भवति इति प्रश्नः सामान्यतया. परिमाणे कर्मणि पूर्वं नाडीमुष्ट्योश्च नाड्याः मुष्टेश्च कर्मत्वं सम्भवति. बहाभ्रेलिहः बहस्य अभ्रस्य एवं नासिकास्तनयोः नासिकायाः स्तनस्य च कर्मत्वं सम्भवति साक्षात्. तत्र कर्मत्व असम्भवरूपशङ्का नास्ति. परं प्रकृते परिमाणे पचः इत्यत्र परिमाणस्य कर्मत्वं कथं तथापि पचधातोः कर्मत्वं पचधातुगत कर्मत्वं परिमाणस्य कथं सम्भवति इत्युक्ते परिमाणपदेन परिमाणवाचकं गृह्यते. असम्भवात् परिमाणपदेन परिमाणवाचकम् इत्युक्ते द्रोणकारी आढक इत्यादिकं येन परिमाणम् उच्यते तत् परिमाणवाचकं. तादृशपरिमाणवाचकं कीदृशं भवेत् इत्युक्ते कर्मणि कर्मसमीपं भवेत्. नाम कर्मविशिष्टं परिमाणवाचकं यत् प्रातिपदिकं तादृशे कर्मण्युपपदे पचधातुः खश् प्रत्ययः भवति. खारीं पचति. कटाहः कश्चन कटाहः कीदृशः वर्तते इत्युक्ते कार्यरूप अन्नपाके समर्थः वर्तते. कार्यपरिमाणक अन्नपाक सामर्थ्यं तस्य वर्तते. भवताम् अवगमनाय 1 लीटर् कुक्कर् 3 लीटर् कुक्कर् तत्र कुक्कर् सामर्थ्यं कियदस्ति इत्युक्ते 2 kg अस्ति 2 लीटर् अस्ति. अथवा वयं चषकं किमपि स्वीकुर्मः तर्हि द्विचषक परिमाणकम् इदं कुक्करिति वक्तव्यं. केजि इति त्यक्त्वा वयं प्रायः गृहेषु चषकं वा अथवा तादृश किञ्चित् लघुभूतं पात्रं स्वीकृत्य नाम तण्डुलस्य परिमाणं स्वीकृत्य पचामः.
इदानीं तत्र कटाहः इत्युक्ते किञ्चित् पात्रविशेषं तत् पात्रविशेषं तस्य सामर्थ्यं कीदृशमस्ति नाम कियदन्नपरिमाण पाचनसामर्थ्यं तस्य अस्ति इत्युक्ते खारीपरिमितान्न खारीपरिमितान्न पचनसामर्थ्यं तस्य अस्ति इत्यर्थे खारी पचति इति विग्रहः तत्र खारी इत्युपपूर्वक खारीरूपपरिमाणवाचक कर्मत्वविशिष्ट खारी इति खारी इति पूर्वपदे पचधातुः कश् प्रत्ययः खारी नस् पच्चु खश् अनुबन्धलोपः खारी अस्सु पच्चु आ इति स्थितम् इदानीं समयस्य प्रातिपदिकसंज्ञा सुब्रुविको सर्वं जातं खारी पच इति जातम् पुनः शप्पु शपानन्तरं खशः शित्वं निमित्तीकृत्य शप्पु तदनन्तरं पहरूपं खारी पच इति स्थितम् इदानीं किं चाणव्ययस्य इति पूर्वं किञ्चित् सूत्रं वयं दृष्टवन्तः तेन सूत्रेण ह्रस्वः ह्रस्वे कृते खारी पच इदानीं एवम् आरुद्दिशतित्यनेन मुमागमे सति मुमागमे अनुस्वारे परसवर्णे च खारिं पचः इति भवति खारिं पचः अनन्तरं वितनखे च एतावत्पर्यन्तं सर्वेषां स्पष्टं वा एकमेव सूत्रं वयं दृष्टवन्तः सामान्यमेव अत्र विशेषः महान् अस्माभिः न दृष्टः अनन्तरं मिथनखे च मिथनखे पचः इत्यनुवर्तते पचधातोः खश् प्रत्ययः भवति कदा इत्युक्ते मितनख उपपदे सति मितनखयोः उपपदयोः पचधातोः कश् प्रत्ययः भवति मितं पचति इत्यर्थे अत्यल्पं काचित् पचति नाम चषकपरिमितमेव अन्नं पचति गृहे विद्यमानानां सर्वेषां कृते तदेव मितं पचति एवं मितं पचति इत्यर्थे मित इत्युपपूर्वक पचधातुः अनेन सूत्रेण खश् प्रत्यये मितं पचा इति रूपं पूर्वोक्ता सर्वा प्रक्रिया अत्र प्रक्रियायां विशेषः कोऽपि नास्ति मितं पचा तत्र ब्राह्मणी नाम अत्र नीप् किमपि नास्ति आदन्तत्वात् अजाद्यचष्टाट् इत्यनेन तादेव भवति इति वक्तुं स्त्रियां रूपं प्रदर्शितम् मितं पचः ब्राह्मणः इत्यपि वक्तुं शक्यते परन्तु अत्र नीवादिकं नास्ति इति वक्तुं मितं पचा ब्राह्मणी इत्युक्तम् अत्यल्पमेव पदार्थं या ब्राह्मणी पचति सा मितं पचा एवं नखं पचा यवागुः नखं पचति इत्यर्थे नख इति कर्मणि उपपदे पचधातोः कश् प्रत्ययः नखं पचा यवागुः इति स्त्रियाम् अस्ति इति अत्रापि विशेषः नास्ति इति कृत्वा स्त्रियाम् उदाहरणं प्रदर्श्यते नखं पचति का इत्युक्ते काचित् यवागुः नाम तत् किं सूप् इति वदामः खलु गञ्जी इत्यादिकं बार्ली गञ्जी इत्यादिकं तत्सर्वम् अत्यन्तद्रवपदार्थत्वेन स्रवति यत् तत् यवागुपदेन उच्यते इदानीम् इयं यवागुः कथमस्ति इत्युक्ते नखं पचति नखमन्ते नखः गोलेन एवं नाम अत्यन्त उष्णतया अस्ति इति स्वीकर्तुं शक्यते अत्यन्त उष्णतया अस्ति इति तथा नास्तु इदानीं एतद् वयं तेलुगुभाषायां वदामः खलु गोरुगच्छति नीळ्ळु इति वदामः खलु तादृशं एवं तादृश औष्ण्यं तत्र अस्ति इत्यर्थे यवागुः कीदृशी अस्ति इत्युक्ते नखं पचा अस्ति नाम अपेक्षित औष्ण्यं तत्र वर्तते पचिदत्र तापवाची एवम् अनन्तरं
विद्धर्षोस्तुतः विध्वरुषोस्तुतः विधु अरिस् इत्येतयोः कर्मणः उपपदयोः तुदधातोः खश् प्रत्ययः भवति विधुं तुदति एवं विधुं तुदति इत्यर्थे विधुच् उपपदयोः तुदधातोः खश् प्रत्ययः विधुं तुदः इति रूपं प्रक्रियायां विशेषः कोऽपि नास्ति विधुं तुदः कः राहुः विधुं ततः हिंसायाम् इति धातुः विधुः इत्युक्ते चन्द्रः चन्द्रं हिनस्ति राहुः तदेव मम मुखात् इदानीं निगच्छदस्ति भवतीपि उक्तम् एवम् अत्र शैत्य अस्ति तदर्थमेव तुलहिंसायाम् इति धातुः तौदादिकः उदाहरणे आदानम् अस्ति तौदादिकः इति कृत्वा शप् न भवति शपं बाधित्वा शप् प्रत्ययो भवति एवं शपं बाधित्वा शप् प्रत्यये सति विधुं तुदः इति भवति विधुं एवम् इदं सर्वम् अस्ति एव एवं उदाहरणं वहाभ्रेलिहः इत्यत्र दृष्टवन्तः वहन्लिहः अभ्रंलिहः वहन्लिहः इत्यत्र लघुप्रतिपन्नः प्राप्तः परन्तु नीत्वा कार्यते एवम् अत्रापि तुदधातुः लघुपदः वर्तते इति कृत्वा लघुपदगुणः प्राप्तः कोऽपि लघुपदगुणः नीत्वा कार्यते एवं विधुत्तुदः अनन्तरम् अरुन्तुदः अरुन्तुदः नाम अरुंषि तुदति इत्यर्थः अरुंषि तुदति इत्यर्थे अरुस् इत्युपपदपूर्वक तुदधातोः अनेन सूत्रेण खश् प्रत्ययः अरुस्सु तुद्दु खश्शु अनुमतिलोपः अरुस्सु तुद्दु आ इत्यस्ति अत्र शप् प्रत्ययः अरुस्सु तुद्दु आ इत्यस्ति पररूपम् इदानीम् अरुस् इत्यत्र सकारस्य न प्रथमम् अरुन् विशराजन्तस्य मुम् इत्यनेन मुमागमः पूर्वमेव इदं सूत्रमागतम् अरुन् विशराजन्तस्य मुम् अरुस् इति शब्दस्य विशत् इति शब्दस्य अजन्तस्य च खिदन्ते उत्तरपदे पदे मुमित्यागमः भवति इत्युक्तम् इदानीं तुद इति खिदन्तोत्तरपदम् अत्र अस्ति अतः एवंविध खिदन्तोत्तरपदे परे पूर्वविद्यमानस्य अरुस् इत्यस्य मुमागमः तेन अरुन्स् तुदा इति जातम् अरुन्स् तुदा इत्यावस्थायाम् इदानीं संयोगान्तस्य लोपः इति सूत्रेण अञ्चस्य सकारस्य लोपः अरुन्स् तुदा अत्र संयोगः सकार नकार संयोगः तत्र अन्ते विद्यमानः वर्णः सकारः सः लुप्यते तेन अरुन् तुदा इति ज्ञातम् इदानीम् अनुस्वारः परसवर्णः अरुन्तुदः अरुन्तुदः इत्युक्ते अरु नाम व्रणं ఇంకా చెప్పాలంటే అరుపదానికి చాలా అర్థాలు ఉన్నాయి ఆ అరుస్సుని బాగా కష్టాన్ని కలిగించేది అందులో వచ్చే రఘువంశంలో అరుంతుది నివాళాన అక్కడ అందుకే రఘువంశస్య इत्युक्ते गजस्य तत्र सन्दर्भे एवमस्ति गजः सवर्णः अस्ति सः गजः किं करोति इत्युक्ते वृक्षस्य सकाशं गत्वा वृक्षे तं व्रणं नाम पीडयति तस्यापि गजस्यापि पीडा भवति आरु नाम आरुषः कारणात् गजस्यापि पीडा भवति चेदपि तद् अपगच्छतु इति धीः गजस्य वर्तते तादृशं दृष्ट्वा तावती वसिष्ठाः हे वसिष्ठाः युष्माकं मयि कृपा न जायते वा तादृशस्य मम अवस्थां ज्ञात्वा मयि नाम भवतां
युष्माकं कृपा न जायते वा इति तत्र संबन्धः वदतु अरुन्तुतः तत्र नाम किम् इत्युक्ते नाम व्रणस्य पीडकः यत्किञ्चित् व्रणः कश्चन उत्पन्नः तस्य पीडा केनचित् स्पर्शेन वा अथवा कथञ्चित् पीडा जाता अन्तः विद्यमान कृपि द्वारा वा पीडा उत्पन्ना तत् सर्वमपि अरुन्तुतपदेन उच्यते एवं मुनिकृते संयोगान्तस्य लोपः अरुन्तुतः एवम् अरुस्सु इत्यत्र सकारान्तमिदमस्ति इति कृत्वा अत्र अरुद्विषजदन्त्यस्य मुक् इत्यनेन नुमागमः भवति सः मित् अस्ति इति कृत्वा मिदशन्त्यात्परः इत्यनेन उकारात् अनन्तरं भवति अनन्तरं सकारस्य लोपो भवति इति पूर्वोक्तप्रक्रिया तदनन्तरम् असूर्यललाटयोः दुषितपोः इति अस्ति असूर्यललाटयोः दुषितपोः असूर्यललाट इत्येतयोः उपपदयोः दुषिधातोः तप्धातोश्च खश् प्रत्ययो भवति इति सूत्रार्थः ఇక్కడ చిన్న సంశయం ఇది ధాతువుని ఇంతవరకు మనం దేనిలో చూసాం కదా పంచమలో చూసాం కదా పంచమానికి ధాతువు కంటే పరమానికి ప్రత్యయం వస్తుంది కాబట్టి ఇక్కడ మరి షష్ఠిలో ఇచ్చారు షష్ఠి నిర్వచనంలో దృష్టి తప్పని షష్ఠి నిర్వచనం ఇచ్చారు अयं प्रश्नः अस्माभिः बहुवारं कृतः एवम् अत्र विषयसप्तमी वा सम्बन्धसामान्ये षष्ठी वा इति उभयमपि स्वीकर्तुं शक्यते विषयसप्तमीं स्वीकुर्मः तर्हि द्विषितपोः विषये खश् प्रत्ययो भवति दृशितपोः विषये दृशितपोः धात्वोः विषये किम् अन्यस्मात् धातोः खश् प्रत्ययः भवति वा दृशितपोः धात्वोः विषये खश् प्रत्ययः भवति इत्युक्ते दृशितपिभ्यां धातुभ्यामेव भवति इदानीं मम विषये इति यदा अहं वदामि तत् कार्यं मम सम्बन्धी भवति वा अन्यसम्बन्धी भवति वा प्रायः मम सम्बन्धी एव भवति मत्सम्बन्धिनी क्रिया सा एवम् अत्रापि दृशितपोः इति अस्ति सप्तमीं वयं स्वीकुर्मः तर्हि वैशेषिकसप्तमी दृशितपोः विषये इति स्वीकृतं दृशितपोः विषये खश् प्रत्ययः भवति कस्मात् धातोः इत्युक्ते पुनः संस्कृतं शब्दस्य शब्दसंज्ञा इति सूत्रं स्वीकृत्य दृशिधातोः तपधातोश्च इति वक्तव्यम् एतत् पञ्चम्यर्थे षष्ठी अस्ति पञ्चम्यर्थे षष्ठी इत्यस्ति तथैव वक्तव्यमिति नास्ति मम आशयः तथापि उक्तं पञ्चम्यर्थे षष्ठी इति काशिकापक्षः सर्वत्रापि पञ्चम्यर्थे षष्ठी इति अवमितस्थले काशिकादिषु उच्यते क्वचित् वैशेषिकसप्तमीं स्वीकृत्य विषये इत्युच्यते क्वचित् उभयमपि त्यक्त्वा सम्बन्धसामान्ये षष्ठी इत्युच्यते दृशितार्थोः तपधातोश्च सम्बन्धत्वेन खश् प्रत्ययो भवति दृशिधातुं तपधातुं च निमित्तीकृत्य तत् सम्बन्धं निमित्तीकृत्य खश् प्रत्ययो भवति एवं ग्रन्थेषु प्रायः बहुत्र पञ्चम्यर्थे षष्ठी इत्येव उच्यते तत्र व्यत्ययोपफलमित्यनेन व्यत्ययः स्वीक्रियते एवं तत् स्वीक्रियते एवमपि अस्ति वैशेषिकसप्तमी अपि बहुत्र स्वीकृता एवं सम्बन्धसामान्ये षष्ठी भवत्यः पश्यन्तु यथा सन्दर्भम् इमे विचाराः भवन्ति यतः इदमेकं सूत्रं नास्ति एवंविधसूत्राणि अष्टाध्याय्यां बहूनि सन्ति एकैव युक्तिः सर्वत्र इति नास्ति यथा सन्दर्भं काचित् युक्तिः क्वचित् स्वीक्रियते एवञ्च अत्र किं जातम् असूर्य उपपदे
असूर्यरूपे कर्मण्युत्पदे द्विषधातोः एवं ललाटरूपे कर्मण्युत्पदे तपुधातोश्च खष्पत्यो भवति। इदानीम् असूर्य उपपदे द्विषधातोः कष्पत्यः भवति इत्युक्तम् इदं कथं सङ्गच्छते इति आदौ प्रश्नः। असूर्य उपपदे द्विषधातोः खष्पत्यः इत्युक्तं तस्य नाम किं समस्तपदं तत्र इत्युक्ते असूर्यं पश्याः इति समस्तपदं तत्र तत्र विग्रहः कथम् उच्यते सूर्यं न पश्यन्ति इति असूर्य पश्याः इति सूर्यं न पश्यन्ति सूर्यं न पश्यन्ति असूर्य पश्या इति समस्तपदम् इदं लोके तथा अस्ति। तत्र विग्रहः कथम् उच्यते इत्युक्ते सूर्यं न पश्यन्ति इति असूर्यं पश्याः इति उच्यते। देन् सूर्यं न पश्यन्ति इत्युक्ते नञ्धातोः क्षम्यतां नञः अव्ययस्य कुत्र अन्वयः अस्ति? नञः अन्वयस्य क्रियायाम् अन्वयः अस्ति। क्रियायां द्विषधातौ क्रियायाम् अन्वयः अस्ति, द्विषधातौ अन्वयः अस्ति। एवञ्च इतः पूर्वं वयं समासप्रकरणे दृष्टवन्तः सापेक्षम् असमर्थवत् इति दृष्टवन्तः। इदानीं नञः अपेक्षा कया साकमस्ति इत्युक्ते क्रिया साकमस्ति। नयः क्रियायाम् अन्वयः अस्ति इत्युक्तं कृत्वा नयः क्रिया साकम् अपेक्षा अस्ति। अतः एवंविध नयः सूर्यशब्देन कथं समासः भवितुमर्हति इति प्रश्नः। असूर्यं पश्याः इत्युक्ते सूर्यं याः स्त्रियः न पश्यन्ति। गोविन्दाనికి ఉదాహరణ సూర్యం పశ్యాः గోవిन्दाనికి అసూర్యం పశ్యాः లలాటం తపః ఇంకో ఉదాహరణం చెప్పేది అక్కడ మాట అన్నిటికి ప్రతికి విషయమే వచ్చింది। ఇంకో ఉదాహరణ ఉండాలి। एवञ्च अत्र नयः क्रियायाम् अन्वयः अस्ति इति कृत्वा सूर्यस्य साकम् अन्वयः अस्ति। अतः अत्र नयः सूर्यपदेन समासः कथं सङ्गच्छते इति प्रश्नः। तस्य समाधानम् अत्र कौमुदीमूले उच्यते। असूर्यमिति असमर्थसमासः। असूर्यमिति असमर्थसमासः नाम सामर्थ्यं नास्ति चेदपि क्वचित् एवं समासः भवति। तदेव गमकत्वात् समासः इति वयं दृष्टवन्तः इतः पूर्वं। तत्र सामर्थ्यं न भवति, सामर्थ्यं नास्ति चेदपि सौत्रसमासः असूर्यं पश्याः इति असूर्य इति शब्दः अस्माभिः न प्रयुक्तः, सूत्रे अयं शब्दः प्रयुक्तः इति कृत्वा अयं सौत्रः समासः। असमर्थः एव अयं समासः, परन्तु असमर्थः समासः कथं सूत्रकारेण कृतः इत्युक्ते गमकत्वात् कृतः इति वक्तव्यं। किं नाम गमकत्वम् इति विचारः अन्यः अस्ति। यत्र एवंविध नाम असामर्थ्यं भवति तत्र यदि केनचित् पदस्य पदान्तरेण नित्यसापेक्षत्वं भवति तर्हि तत्र एवम् असामर्थ्यम् अस्ति चेदपि समासः भवति। उदाहरणमेकं पश्यामः। उदाहरणमपि वयं बहुवारं दृष्टवन्तः एव। देवदत्तस्य गुरुकुलम् इति प्रसिद्धम् उदाहरणं। देवदत्तस्य गुरुकुलम् देवदत्तस्य गुरुकुलम् इत्युक्ते इदानीं गुरोः प्रथमं देवदत्तपदेन अन्वयः अस्ति इति कृत्वा गुरुकुलम् इति प्रयोगः समासः एव तत्र न घटेत्। गुरोः कुलं गुरुकुलं, गुरुः कस्य? देवदत्तस्य। अतः अत्र गुरुपदस्य देवदत्तपदेन नित्यं सापेक्षम् अस्ति इति कृत्वा सापेक्षत्वम् अस्ति इति कृत्वा
देवदत्तस्य गुरुकुलमिति समास एव न स्यात् खलु इति प्रश्नः। यथा अत्र तथा तत् समानरीत्या तत्र देवदत्तस्य गुरुकुलम्। इदानीं गुरोः कुलं गुरुकुलम् इति समासः कथं वा कर्तुं शक्यते? यावत्पर्यन्तं देवदत्तरूपशिष्यः नास्ति तस्य गुरुत्वं न सम्भवति। अतः गुरुपदस्य देवदत्तपदेन साकं आकाङ्क्षा अस्ति इति कृत्वा अत्र गुरुपदस्य कुलशब्देन साकं समासः नैव भवेत् इति प्रश्नः। गुरुपदस्य कुलपदेन साकं समासः नैव भवेत्। अतः असामर्थ्यात् गुरुपदस्य प्रथमं देवदत्तपदेन आकाङ्क्षा अस्ति इति कृत्वा देवदत्तपदे पदस्य गुरुपदेन साकं प्रथमं यदा समासः भवति तदनन्तरं कुलपदेन साकं समासः क्वचित् भवितुम् अर्हेत्। परन्तु इदानीं देवदत्तम् अपरित्यज्य गुरोः कुलं गुरुकुलम् इति समासः कथं वा भवति इति प्रश्नः। असामर्थ्यं तत्रापि अस्ति। तत्र समाधानं किमुक्तम् इत्युक्ते गमकत्वात् समासः तत्र भवति इत्युक्ते। गमकत्वं नाम किम् इत्युक्ते देवदत्तपदस्य गुरुपदस्य नित्यं साकाङ्क्षत्वं वर्तते। यतः गुरुशब्दः देवदत्तादित्वं विना नैव सम्भवति। गुरुः इत्युक्ते कस्य गुरुः इति प्रश्नः भवति खलु। कोऽपि शिष्यः एव नास्ति अयं गुरुः इत्युच्यते वा? यदि कश्चित् शिष्यः अस्ति चेदेव तस्य गुरुत्वम्। अतः गुरुवादिशब्दानां देवदत्तादि प्रयोगपरस्परमेव गुरुत्वं सम्भवति। भगवति भक्तः भागवतः स्वे भाषणं वस्ते कदा तदपि एतत् शवभागवतो भक्तः एवम् उदाहरणं वयं प्रायः अस्मिन्नेव समये वयं दृष्टवन्तः इति मन्ये। अस्यामेव कक्षायाम् अहं विचारं बहुवारं कृतवन्तः इति अहं स्मरामि। एवञ्च तादृशं ज्ञातं देवदत्तपदस्य गुरुपदस्य च नित्यम् आकाङ्क्षा अस्ति इति कृत्वा गुरुपदस्य कुलशब्देन साकं समासः भवत्येव इत्युक्तम्। तत्र गुरुकुलपदयोः समास अप्रवृत्तो बाधकं किमपि नास्ति। यतः नित्यसापेक्षत्वं गुरुदेवदत्तपदयोः वर्तते। अथवा अतः अत्र सापेक्षत्वम् अस्ति चेदपि समासः भवति। एवम् अत्रापि असूर्य इत्यत्र याः स्त्रियः कदापि सूर्यं न पश्यन्ति इति विवक्षितः अर्थः इति कृत्वा अत्रापि तादृशं नित्यसापेक्षत्वम् अस्ति इति कृत्वा अत्र सूत्रकारैः तथा असमर्थसमासः प्रयुक्तः। अरयश्च ते षट् तदनन्तरम् अरिशब्देन साकं कथं समासः भवति इति प्रश्नः। अरिषद्वर्गः इत्यादिकं बहुविध पदानि एवम् असमस्तपदानि सन्ति। असमर्थपदानि असूर्यमिति असमर्थसमासः किमर्थम् इत्युक्ते दृशिना नन्यः सम्बन्धात्। नन्यः प्रायकमेषां खलितं शिवप्रतिको अस्ति ఇక్కడ प्रायकमेषां खलितं सामान्यस्य समासने నువ్వు సమాస్ కుస్మాలు పక్కన పెట్టుకుంటే సిద్ధాంత కౌముది తాత్పర్యమే సమాస్ కుస్మాలు. నువ్వు సమాస్ కుస్మాలు పక్కన పెట్టుకుని చెప్తే అన్ని అందులోనే ఉంటాయి. నా నోటి కూడా అప్పుడు మీరు చెప్పిన వచ్చి చదువుతున్నాను. అప్పుడు సమాస్ కుస్మాల్లో సమాసాలు అన్ని సిద్ధాంత కౌముదిలో ఉండేవన్నీ నేనే చెప్పారు. అందుకే అది గుర్తొచ్చింది చెప్పాను. ప్రాయకమేషాం ఎప్పుడు చెప్పావు సిద్ధాంత కౌముది అసలు చదవక్కర్లేదు. శబ్దమంజరి మొత్తం చదివితే చాలు. శబ్దమంజరిలో ఈ సమాస్ కుస్మాలు రామాయణం కలిపి అన్ని కలిపి ఉంటాయి. ఆయన తాత్పర్యం ఏంటంటే సిద్ధాంత కౌముది యొక్క మొత్తం శబ్దమంజరి అంతే అంతే. శబ్దమంజరి స్పష్టంగా అన్ని అర్థమైనట్టు చదివితే అన్ని తెలుసుకుంటే సిద్ధాంత కౌముది సగం చదివేసినట్టే. నువ్వు ఆ సిద్ధాంత కౌముది పక్కన పెట్టుకుని సమాసాలు అంటే మనం సమాస ప్రకారంగా వెళ్ళిపోవద్దండి. సంతోషం చెప్పాను నైతే స్వకృతి ఇత్యాది మీ చిన్నప్పుడు చెప్పారు అవన్నీ. మీ చిన్నప్పుడు చెప్పారు అవన్నీ.
याः स्त्रियः सूर्यमपि न पश्यन्ति ताः असूर्यं पश्याः। अत्र असूर्यम् इति कर्मण्युपपदे द्विषधातोः कष्प्रत्ययः असूर्या दृश्यु थश्यु असूर्या दृश्यु इत्यस्ति। षित्वात् शप्पु पुनः पररूपं शप्पु प्रत्ययं निमित्तीकृत्य दृश्यधातोः पार्थात्मा इत्यादि सूत्रेण पश्यादेशः पश्य इति जातं। पश्य इति अदन्तः आदेशः। असूर्य पश्य इदानीं पुनः अतोगुणी इत्यनेन पररूपं पश्य असूर्य पश्य असूर्य पश्य। इदानीम् अजन्तत्वात् अरुद्विषद् अजन्तस्य मुम् इत्यनेन मुमागमः अनुस्वारः पररूपम् असूर्यं पश्याः इति सिद्ध्यति। सूर्यं न पश्यन्ति इति असूर्यं पश्याः राजदाराः। अत्रापि असमर्थः भवति वा असमर्थी भवति वा? असूर्यं पश्याः इत्यत्र अस्ति। इदानीम् असूर्यम् इत्यत्र अस्ति। असूर्य पश्याः इति अनेन सूत्रेणेव उच्यते इति कृत्वा अत्र नास्ति। अत्र उपमतिम् इत्यनेन समासः भविष्यति, तत्र बाधः नास्ति। असूर्यम् इत्यत्र तावत् असमर्थसमासः। तदा असूर्यशब्दस्य अर्थः कः इत्युक्ते न सूर्यः असूर्यः तम् असूर्यम् इति अर्थः नास्ति अत्र। सामान्यतया असूर्यशब्दस्य बहुधा विग्रहः वक्तुं शक्यः। न सूर्यः असूर्यः तम् असूर्यम् इति एकया रीत्या, अथवा न विद्यते सूर्यः यस्य सः असूर्यः तम् असूर्यम् इति अन्यया रीत्या। एवं वयं यथासम्भवं विग्रहान् उक्त्वा अवगन्तुं शक्नुमः। परन्तु अत्र सन्दर्भे तादृशविग्रहः कोऽपि नैव उपपद्यते। अतः अत्र असूर्यशब्दस्य विग्रहः कथम् इत्युक्ते न सूर्यः असूर्यः इति सूर्यपदे पदेन नयः समासः तद् अन्वयः नास्ति। नयः अन्वयः कथम् इत्युक्ते त्रिषिधातुना नयः अन्वयः क्रियायाम् इति कृत्वा अत्र अन्वयः कर्तव्यः। वस्तुतः भवतीनां प्रश्नम् इतोपि किञ्चित् पश्यामः। अत्र असूर्यं पश्याः इति विग्रहं यदा वदामः, असूर्यं पश्याः असूर्यम्, इदानीम् असूर्यं पश्याः इत्यत्र लौकिकविग्रहे असूर्यशब्दः अस्ति। लौकिकविग्रहे असूर्य इति नञ् अस्ति। तत्र पश्याः इत्यत्र दृशिक्रियायाम् अन्वयः, असूर्य इत्यत्र नञः। अतः अयम् असमर्थसमासः इत्युच्यते। वयम् अन्यं कञ्चन नैतत्विषसमासं स्वीकृत्य पश्यामः, तदा इतोपि स्पष्टता भवति। उदाहरणार्थं अज्ञानं त्यज इति किञ्चित् वाक्यमस्ति। अज्ञानं त्यज इति वाक्ये कथम् अर्थः इत्युक्ते अज्ञानं न ज्ञानम् अज्ञानं तत्यज, ज्ञानभिन्नं त्यज। त्याजने नाम त्यजनक्रियायां किम् अन्वेति इत्युक्ते ज्ञानभिन्नम् अन्वेति। त्यज किं त्यज इत्युक्ते ज्ञानभिन्नं त्यज। अत्र सामर्थ्यं वस्तुतः अस्ति, अत्र क्लेशः नास्ति। न ज्ञानम् अज्ञानम् इदं त्यज, अत्र कष्टं नास्ति, क्लेशः नास्ति। तथा अत्र वक्तुं न शक्यते असूर्यं पश्य अथवा अज्ञानं त्यज इत्यस्य अथवा तदेव वयम् अहं किं चिन्तयामि इत्युक्ते दृश्यधातुमेव स्वीकृत्य उदाहरणं प्रदर्शयितुम् इष्टवान्, तदा इतोपि स्पष्टता भवति इति कृत्वा तदेव दृश्यधातुमेव यदा वयं स्वीकुर्मः तदा इतोपि स्पष्टता अस्माकं भवति। नास्ति दृश्यधातोः अमनुजं पश्य इत्यस्ति।
अमनुजं पश्य इदानीम् अमनुजं पश्य इति वाक्यम् इदानीम् अमनुजम् इत्यत्र समासः अस्ति नामनुजः अमनुजः तम् अमनुजं पश्य दर्शनक्रियायां कर्म मनुष्यभिन्नः कुड्यं वा वृक्षः वा शाखा वा यत्किञ्चित् ఇక్కడ ఏమీ లేదు. अमनुजं पश्य दर्शनक्रियायां कर्म मनुष्यभिन्नः मानवभिन्नः स्थाणुः वा वृक्षः वा स्तम्भो वा यत्किञ्चित् तथा यत्किञ्चित् मानवभिन्नः सर्वोऽपि तत्र कर्मत्वेन अन्वेतुं शक्यते मानवभिन्नः सर्वमपि वस्तु तत्र अन्वेतुम् अर्हति इदानीं तद्वत् असूर्यं पश्य इत्यस्ति असूर्यं पश्य पुनः अत्र महान्तः क्लेशाः सन्ति इदानीम् अत्र पश्यन्ति इति पश्याः इति वक्तव्यं पश्यन्ति इति पश्याः पूर्वम् अमानवं पश्येत् इत्यत्र पश्येति लोडन्तम् अमानवं पश्य इत्युक्ते मानवभिन्नं पश्य नाम दर्शनक्रिया नाम दर्शनक्रियायाः लोडन्त प्रयोग लोड् मध्यपुरुषे एकवचनान्तं तत् पश्य इति इदानीम् अत्र असूर्यं पश्याः इति पश्य इति तथा नास्ति पश्यन्ति इति पश्याः पश्यन्ति इति पश्याः ञप्रत्ययान्तम् इति स्वीकर्तव्यं ञप्रत्ययान्तं पश्यन्ति इति पश्याः इत्यस्ति इदानीं पश्यन्ति इति पश्याः इत्युक्ते इदानीं कं पश्यन्ति इत्युक्ते असूर्यम् इति तत्र अस्ति सूर्यभिन्नं सूर्यभिन्नं पश्यन्ति सूर्यभिन्नं पश्यन्ति So it doesn't make any sense. ఇక్కడ మనకు కావాల్సిన సూర్యం నా పశ్యంతి అంట సూర్యుని చూడరు ఎప్పుడు అంతఃపురంలోనే ఉంటారు అని చెప్పాలి तदेव तत्र क्लेशः कुत्र जातः इत्युक्ते पश्य इति लोडन्तप्रयोगस्य एवं न्यदन्तप्रयोगस्य च भेदः अस्ति अत्र असूर्यं पश्यः इत्युक्ते अत्र द्विषुधातोः सम्बन्धः नयः वर्तते न तु नयः सम्बन्धः सूर्यस्य इति कृत्वा अत्र असामर्थ्यम् अस्ति पूर्वं चिन्तितं परन्तु तत् दृढं चिन्तनं नास्ति तत् इतोपि परिष्कारादिकं बहु किञ्चित् कर्तव्यमस्ति तत् पुनः पश्यामः यत् तथा पश्यामः तर्हि सः आसमर्थसमासः एव नास्ति इति भासते तत्र इतोपि चिन्तनम् अपेक्षितम् एवञ्च प्रयुक्तमनुसरामः यदि शक्यते तर्हि अग्रिमकक्षायां तत् पश्यामः असूर्यं पश्याः असूर्यमिति असमर्थसमासः विष्णानयः सम्बन्धात् सूर्यं न पश्यन्ति इति असूर्यं पश्याः राजदाराः प्रक्रिया पूर्वमुक्ता इदानीं विजयमहोदयाः भवतीनां प्रश्नस्य समाधानं किमपि प्राप्तं वा न प्राप्तं वा आमां बहवः उदाहरणं दत्तवान् एव परन्तु मम सन्तुष्टिः नास्ति तत्र इतोपि चिन्तनं कर्तव्यमस्ति यदि शक्यते तर्हि पुनः प्रसङ्गान्तरे सन्दर्भान्तरे पश्यामः एवं गच्छन्तु चिन्ता नास्ति अद्य विलम्बेन एवम् अन्येषामपि गमनम् अनिवार्यमस्ति वा यथा यतः सर्वेषां कार्यान्तराणि भवेयुः तदर्थं सूच्यते यदमेकं दृष्ट्वा त्यजामः अस्तु तर्हि गच्छामः ललाटं तपः ललाटं तपति ललाटं तपः ललाटं तपः इत्यत्र ललाटरूपकार्मोपपदे तपधातोः कष्प्रत्ययः पुनः अत्र पूर्वोक्तप्रक्रियायां किमपि भेदः नास्ति
आदितत्वात् विभागः अनुस्वारः परसवं सर्वं भवति तेन ललाटं तपः इति सिद्ध्यति ललाटं तपः सूर्यः ललाटं तपति अनन्तरं తెలుగులో ఎక్కడైనా మీరు ప్రయోగం విన్నారంటే ప్రసిద్ధం. అవును అవును అవును. अनन्तरम् उग्रं पश्येरमद पाणिन्धमाश्च इति सूत्रं तत् अग्रे पश्यामः अग्रिमकक्षायां पश्यामः यतः विलम्बः जातः मम आगमनेपि अत्र पूर्वम् अन्या कक्षा मम आसीत् तस्याः कक्षायाः समाप्तम् अस्माकं हस्ते न भवति तन्निमित्तीकृत्य एवम् अस्तु वयम् अग्रिमकक्षायां मिलिष्यामः మీ ఇష్టం అండి మీరు ఏం చేద్దామంటే చాలా ఎందుకంటే పండగ కాబట్టి నాకు అంటే సాయంత్రం చూద్దామా అలాగే ఓకే ఓకే